નારાયणा अखिलगुरो भगवन् नमस्ती નારાયણિયમ દશകം 38 શ્રી કૃષ્ણાવતાર આનંદરૂપ ભગવાનય દેવતારે પ્રાપ્તે પ્રદિત ભવદંગનિનીમાણેહી કાન્દીવ્રજૈવીવ ઘનાધન મંડલેત્્યાં આવ્ર रुचे किलवशवेला आशाशु शीतलतराशु पयोदतो यैः आशाशिताब्तिविवसेषु च सज्जनेषु नैषागरोदयविधौ निशिमध्यमाया क्लेशा बह श्रीजगतां त्वमिहा सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द नारायण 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 मल्बुदम् बालगमम्बुजे चणम् चतुर्भुजं शङ्ग गधार्युधायुधम् श्रीवल्सलश् मङ्गल शोभि कौस्तुभम् पीताम्बरम् सान्द्र पयोद सौभगम् महागवैडूर्य किरीड विरोचमानम् वसुदैव ऐच्छद देवक्याम् देवरूपिण्या विष्णु सर्वगुहाशयः आवीरासीत् यदा प्राच्याम् ऋषु दुरिव बाल्यस्पृशा ददुषा शृङ्गारिवारि जगदा परिभासितेन मेघासितेन परिलेसिद सुदिगेः वक्षःस्थली सुखनिलीन विलासिलक्ष्मी मन्दा च लक्षिद खडाक्ष विमोच भेदैः तन्मन्दिरस्य गलकं सकृतामलक्ष्मी उन्माजयन्निव विराचित वासुदेव शौरिस्तु धीरमुनिमण्डल चेतसोऽपि दूरस्तिदम्ब पुरुदीक्षनिच्छेषणाभ्याम् आनन्दबाष पुरगोगम गग्गदार्द्रः तुष्टावदृष्टिमगरन्दर सम्भवन्दम् देव प्रसीद परपूरुष बवल्ली निदात्र समनेत्र खलाविलासिन् हे दानपा कुरु कृपा गुरुभिक्कडाक्षैः इत्यादितेन मुदितेन चिरम् लुदो भूः मात्रा च नेत्रसलिला स्रिदगात्र वल्ल्या स्तोत्रैरभिश्च्युदगुण करुणालयस्त्वम् प्राचीन जन्म प्रतिबोध्यथाभ्या मा दुर्गिरा ददिद मानुष बालवेषम् त्वत्प्रेरिदस्तदनुनन्द तनूजया ते सखि सूरसूनुः त्वाम् अम्बोरुहस्तकलकम् स किशोरम्यम् जादा तदा पशुमसत्मनि योगनिद्रा निद्राविमुद्रितमदा कृद पौरलोकम् त्वत्प्रेरणाद् किमिव चित्रमचेतनैर्यत् द्वारैः स्वयम् शेषेण भूरि खणवारिदवारिनाथ स्वैरम् प्रदर्शित पदो मणिदीपिनेन त्वाम् धारयन् सकलु धन्यतमप्रशस्ते स्वयम् त्वमीश मम नाशय रोगवेघा नारायणा अखिलगुरो भगवन्नमस्ते सर्वत्र கோவிந்தா கோவிந்தா கிருஷ்ணா குருவாயூரப்பா நாராயணா நாராயணா நாராயணா